एकादश स्कंदः अथ त्रयोविंशोऽध्यायः 23rd chapter from श्लोका 43 द्विज उवाच नायं जनो मे सुख दुःख हेतुः न देवतात्मा ग्रह कर्म कालाः मनः परं कारणमामनन्ते संसार चक्रं परिवर्तयेद्यत् मनोगुणान् वै सृजते बलीयः ततश्च कर्माणि विलक्षणानि शुक्लानि कृष्णान्यतलोहितानि तेभ्यः सवर्णाश्रितयो भवन्ति मनोगुणान् वै सृजते बलीयः ततश्च कर्माणि विलक्षणानि शुक्लानि कृष्णान्यतलोहितानि तेभ्यः सवर्णाश्रितयो भवन्ति अनेह आत्मा मनसा समीहता हिरण्मयो मत्सक उद्वचष्टे मनस्वलिङ्गं परिगृह्य कामान् जुषन्निबद्धो गुणसङ्गतोऽसौ अनीह आत्मा मनसा समीहता हिरण्मयो मत्सख उद्विचष्टे मनस्वलिङ्गं परिगृह्य कामान् जुषन्निबद्धो गुणसङ्गतोऽसौ दानं स्वधर्मो नियमो यमश्च श्रुतं च कर्माणि च सद्व्रतानि सर्वे मनो निग्रह लक्षणान्ताः परो हि योगो मनसः समाधिः
परधियोगो मनसः समाधिः परधियोगो मनसः समाधिः दानं स्वधर्माणि यमायमश्च श्रुतं च कर्माणि च सद्व्रतानि सर्वे मनोनिग्रहलक्षणान्ताः परधियोगो मनसः समाधिः समाहितं यस्य मनः प्रशान्तम् समाहितं यस्य मनः प्रशान्तम् समाहितं यस्य मनः प्रशान्तम् दानादिभिः किं वद तस्य कृत्यम् दानादिभिः किं वद तस्य कृत्यम् दानादिभिः किं वद तस्य कृत्यम् असंयतं यस्य मनो विनश्यते असंयतं यस्य मनो विनश्यते असंयतं यस्य मनो विनश्यते दानादिभिश्चेदपरं किमेभिः दानादिभिश्चेदपरं किमेभिः दानादिभिश्चेदपरं किमेभिः समाहितं यस्य मनः प्रशान्तम् दानादिभिः किं वद तस्य कृत्यम् असंयतं यस्य मनो विनश्यते दानादिभिश्चेदपरं किमेभिः मनोवशेन्येह्य भवन् स्वदेवा मनोवशेन्येत्य भवन् स्मदेवा मनोवशेन्येत्य भवन् स्मदेवा मनश्च नान्यस्य वशं समेति मनश्च नान्यस्य वशं समेति मनश्च नान्यस्य वशं समेति भीष्मो हि देवः सहसस्सहीयान् भीष्मो हि देवः सहसस्सहीयान् भीष्मो हि देवः सहसस्सहीयान् युञ्ज्याद्वशेतं स हि देवदेवः युञ्जाद्वशेतं स हि देवदेवः युञ्जाद्वशेतं स हि देवदेवः मनोवशेन्येत्य भवन् स्मदेवा मनश्च नान्यस्य वशं समेति भीष्मो हि देवः सहसस्सहीयान् युञ्जाद्वशेतं स हि देवदेवः तं दुर्जयं शत्रुमसह्य वेगमरुन्दुदं तन्न विजित्य केचित् जयं शत्रुमरञ्जमेकं तन्न विजित्य तं दुर्जयं शत्रुमसङ्गमेकं तन्न विजित्य कुर्वन्त्य सद्विग्रहमत्यमत्यैः कुर्वन्त्य सद्विग्रहमत्रमध्ये कुर्वन्त्य सद्विग्रहमत्रमध्ये मित्राण्युदासीनरिपूर्णिमूढाः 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 तं दुर्जयं शत्रुमसङ्गवेदमन्तुदं तन्न विजित्य केचित् कुर्वन्त्य सद्विग्रहमत्रमध्ये मित्राण्युदासीनरिपूर्णिमूढाः देहं मनोमात्रमिमं गृहीत्वा देहं गृहीत्वा देहं मनोमात्रमिमं गृहीत्वा ममाहमित्यन्दधियो मनुष्याः मानित्यं दधियो मनुष्याः मानित्यं दधियो मनुष्याः एषोऽहमन्योऽयमिति भ्रमेण एषोऽहमन्योऽयमिति भ्रमेण एषोऽहमन्योऽयमिति भ्रमेण दुरन्तपारे
तमसि भ्रमन्ति जनस्तु हेतुः सुखदुःखयोश्चेत् किमात्मनश्चात्र भौमयोस्तत् जिह्वां क्वचित् सन्दशति स्वदद्भिः तद्वेदनायां कथमाय कुप्येत् जिह्वां क्वचित् सन्दशति स्वदद्भिः दुःखस्य हेतुर्यदि देवतास्तु किमात्मनस्तत्र विकारयोस्तत् यदङ्गमङ्गेन निहन्यते क्वचित् क्रुध्येत कस्मै पुरुषस्वदेहे दुःखस्य हेतुर्यदि देवतास्तु किमात्मनस्तत्र विकारयोस्तत् यदङ्गमङ्गेन निहन्यते क्वचित् क्रुध्येत कस्मै पुरुषस्वदेहे आत्मा यदि स्यात् सुखदुःखहेतुः किमन्यतः तत्र निजस्वभावः न हि आत्मनोऽन्यद्यदितन्दृशा स्यात् क्रुध्येत कस्मात् न सुखं न दुःखम् आत्मा यदि स्यात् सुखदुःखहेतुः किमन्यतः तत्र निजस्वभावः न हि आत्मनोऽन्यद्यदितमृषा स्यात् क्रुध्येत कस्मात् न सुखं न दुःखम् ग्रहानिमित्तं सुखदुःखयोश्चेत् ग्रहानिमित्तं सुखदुःखयोश्चेत् किमात्मनोजस्य जनस्य ते वै आत्मनायस्य जनस्य देवै किमात्मनायस्य जनस्य देवै ग्रहै ग्रहस्यैव वदन्ति पीडाम् ग्रहे ग्रहस्यैव वदन्ति पीडाम्
क्रुध्येत कस्मै पुरुषः ततोऽन्यः क्रुध्येतकस्मै पुरुषः ततोऽन्यः क्रुध्येतकस्मै पुरुषः ततोऽन्यः ग्रहानिमित्तं सुखदुःखयोश्चेत् किमात्मनो यस्य जनस्य देवै ग्रहैर्ग्रहस्यैव भजन्ति बीजान् क्रुध्येतकस्मै पुरुषः ततोऽन्यः कर्मास्तु हेतुः सुखदुःखयोश्चेत् कर्मास्तु हेतुः सुखदुःखयोश्चेत् कर्मास्तु हेतुः सुखदुःखयोश्चेत् किम् आत्मनः तत्ति जडा जडत्वे किम् आत्मनः तद्धि जडा जडत्वे किम् आत्मनः तद्धि जडा जडत्वे देहस्त्वचित् पुरुषोऽयं सुपर्णः देहस्त्वचित् पुरुषोऽयं सुपर्णः देहस्त्वचित् पुरुषोऽयं सुपर्णः क्रुध्येत कस्मै न हि कर्ममूलम् क्रुध्येत कस्मै न हि कर्ममूलम् क्रुध्येत कस्मै न हि कर्ममूलम् कर्मास्तु हेतुः सुखदुःखयोस्त्वेत् किमिमात्मनः तद्धि जडा जडत्वे देहस्त्वचित् पुरुषोऽयं सुपर्णः क्रुध्येत कस्मै न हि कर्ममूलम् कालस्तु हेतुः सुखदुःखयोश्चेत् कालस्तु हेतुः सुखदुःखयोश्चेत् कालस्तु हेतुः सुखदुःखयोश्चेत् किमात्मनः तत्र तदात्मकोऽसौ किमात्मनः तत्र तदात्मकोऽसौ किमात्मनः तत्र तदात्मकोऽसौ नाग्नेर्हितापो न हिमस्य तत्स्यात् नानर्हितापो न हिमस्य स्यात् नानर्हितापो न हिमस्य स्यात् क्रुध्येत कस्मै न परस्य द्वन्द्वम् क्रुध्येत कस्मै न परस्य द्वन्द्वम् क्रुध्येत कस्मै न परस्य द्वन्द्वम् कालस्तु हेतुः सुखदुःखयोश्चेत् किमात्मनः तत्र तदात्मकोऽसौ नानर्हितापो न हिमस्य तत्स्यात् क्रुध्येत कस्मै न परस्य द्वन्द्वम् न केनचित् क्वापि कथञ्चनास्य केनचित् वापि कथञ्चनास्य न केनचित् वापि कथञ्चनास्य द्वन्द्वोपरागः परतः परस्य द्वन्द्वोपरागः परतः परस्य द्वन्द्वोपरागः परतः परस्य यथाहवः संश्रुतिरूपिणः स्यात् संस्कृतिरूपिणः स्यात् यथाहमः संस्कृतिरूपिणः स्यात् एवं प्रबुद्धो न बिभेति भूतैः प्रबुद्धो न बिभेति भूतैः एवं प्रबुद्धो न बिभेति भूतैः न केनचित् क्वापि कथञ्चनास्य द्वन्द्वोपरागः परतः परस्य यथाहमः संस्कृतिरूपिणः स्यात् एवं प्रबुद्धो न बिभेति भूतैः एतां स आस्थाय परात्मनिष्ठाम् एतां स आस्थाय परात्मनिष्ठा एतां स आस्थाय परात्मनिष्ठा अध्यासिता पूर्वतमैर्महर्षिभिः मध्यादिजां पूर्वतमैर्महर्षिभिः अहं तरिष्यामि दुरन्तपारम् अहं तरिष्यामि दुरन्तपारम् अहं तरिष्यामि दुरन्तपारम् तमो मुकुन्दाङ्घ्रिनिषेवयैव मुकुन्दाङ्घ्रिनिषेवयैव तमो मुकुन्दाङ्घ्रिनिषेवयैव
महर्षिभिः अहं करिष्यामि दुरन्तपारम् तमोमुकुन्दान्ध्रिनिषेवयैव श्रीभगवानुवाच श्रीभगवानुवाच निर्विद्य नष्टद्रविणो गतक्लमः प्रव्रज्यगा पर्यटमान इत्थम् निराकृतो सद्भिरपि स्वधर्मात् निराकृतो सद्भिरपि स्वधर्मात् अकम्पितो मुनिराहगाथा अकम्पितो मुनिराहगाथान् श्रीभगवानुवाच निर्विद्यनस्तद्रविणो गतक्लमः प्रव्रज्यगान्मय्यतमानयुद्धम् निराकृतसद्भिरपि स्वधर्मात् अकम्पितो मुनिराहगाथान् सुखदुःखः प्रदो नान्यः पुरुषस्यात्मविभ्रमः मित्रोदासीनरिपवः संसारः तमसकृतः सुखदुःखं प्रदो नान्यः पुरुषस्यात्मविभ्रमः मित्रोदासीनरिपवः संसारः तमसकृतः तस्मात् सर्वात्मना तात निगृहाण मनोधिया सर्वात्मना निग्रहाणमनोधिया मय्यावेशितया युक्त एतावान् योगसङ्ग्रहः तस्मात् सर्वात्मना निग्रहाणमनोधिया मय्यावेशितया युक्त एतावान् योगसङ्ग्रहः य एतां भिक्षुणा गीतं ब्रह्मिष्ठां ब्रह्मनिष्ठां समाहितः धारयन् श्रावयन् शृण्वन् द्वन्द्वैः नैवाभिभूयते धारयन् श्रावयन् शृण्वन् नैवाभिभूयते धारयन् श्रावयन् शृण्वन् नैवाभिभूयते य एतां भिक्षुणा गीतां ब्रह्मनिष्ठां समाहितः धारयन् श्रावयन् शृण्वन् नैवाभिभूयते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 13 श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 13 इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 13